तृतीयोऽध्याय उद्यद्भानुसहस्रकान्तिमरुणाक्षोमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जैर्दधतीं त्रिनेत्रविलसद् वक्तारविन्दाश्रियां देवीं बद्धहिमांशुरत्नमुकुटां वन्दे अरविन्दस्थिताम्। ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीचक्षुरः कोपाद् योदधूमथाम्बिकां स देवीं सरवर्षेण ववर्ष स मरे असुरः यथा मेरुगिरेः शृङ्गं त्वयवर्षे अणतो यद तस्य छित्त्वा ततो देवी लील एव शरोत्करान् जगान तुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेद च धनुः सद्योध वजं चातिशिमुच्छितं विव्याध चैव गात्रेषु छिन्नधन्वा नमाशुगेः सच्छिन्नधन्वाविरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरो असुरः सिंहमाहत यखड्गेन तृष्णधारे अणमूर्धनि आजगान भुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दनं ततो जग्राह शूलं स कोपादरु अणलोचनं चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुय्य च ततच्छूलं स तथा तेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतो आजगाम गजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाद्रुतं हुंकाराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिनिपतितां दृष्ट्वा कोडसमन्वितः चिक्षेप चामरः शूलं बाणे स तदपिशाच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धे न युयुधे तेनोच्चे स्त्रीदशारिणा युध्यमानो ततस्तोतु तस्मान्नागान् महिं गतो युयुधाते अतिसंरब्धो प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश् चामरस्य पृथक् कृतम् उदघ्रश्चरणे देव्या शीलावृक्षादिभिर्हतः दन्तमुष्टितलेश्चैव करालश्च निपातितः देवी क्रुद्धा गदापाते चूर्णयामास चोद्धतं वस्कलमभिन्दीपालेन बाणैस्ताम्रं तथान्धकम् उग्रस्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी बिडालस्यासिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरण्येयम अक्षयम् एवं संक्षीयमाणे तु स वसेन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गृणान्
कामश्चित् तुण्डप्रहारेण क्षुरक्षेपेस्तथा परान् लाङ्गुलताडितामश्चान्यान् शङ्गाभ्यां च विदारितान् वेगेन कामश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामासभूतले निपात्य प्रमथानिकमभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतल शृङ्गभयां पर्वतानुचचामस चिक्षेप च ननाद च वेगभ्रम अणविक्षुण्णा महितस्य यशिर्यत लाङ्गुलेना हतस चावधीः सर्वतः धूतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्गणाः श्वासानिलासताः शतशो निपेतुर्न बसो अचला इति क्रोधसमाधमात् मापतान्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वदाय तदाकरोत् साक्षिप्तवातस्यवेपाशं तं बबन्ध महासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महाम्रदे ततः सिंहोऽभवत् सद्यो यावत् तस्यां विकाशिरः छिन्नत्तीतावत्पुरुषः खड्गपाणिरदृश्यत ततः एवाशुपुरुषं देवी चिच्छे दशायकेः तं खड्गचर्मणा सार्धं ततः सोऽभून् महागजः करेण च महासिंहं तं च कर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरक्रन्तत ततो महासुरो भूयो महिषं पुरास्थितः तथैव क्षोभयामास त्रैलोक्यां स चराचरं ततः क्रुद्धा जगन्माता चण्डिकापा नमुत्तमं पपौ पुनश्चैव जहासारु अणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रत्युभूधरान् सा च तान् प्रहितामस्तेन चूर्णयन्ती शरोत्करैः उवाच तं मदोद्धूत मुखरागाकुल अक्षरम् देव्योवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया वै हते अत्रैव गर्जिष्यन्त्या सुदेवताः ऋषिरुवाच एवमुक्ता समुत्पत्य सा आरूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनेन मताडयत ततः सोऽपि प्रदा आक्रान्तस तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीद देव्याभिर्ये अणसंव्रतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरसः छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मुः सकलादेवतागणः तुष्टुवुस्तां सुरादेवीं
सह देव्यर्महर्षिभिः जगुर्गन्धर्वपतयो ननतुश्चाप्सरो गणाः। ओम जय जय मार्कंडेय पुराणे श्रावणिके मन्वन्तरे सत्या सन्तु यजमानस्य कामाः।